नमस्ते डिग्री प्रथम वर्षम द्वितीय सेमिस्टर भगवद्गीता श्लोकाः क्वेश्चन नंबर 3 श्लोकं पूरयेत Introduction. These shlokas are taken from the lesson Daivasura Sampad Vibhaga Yoga in the 16th chapter of the Bhagavad Gita, a part of the Mahabharata, written by sage Vedavyasaha. Abhayam Sattva Samshuddhir Jnana Yoga Vyavasthitihi Danam Damascha Yajñascha Svajjayastapa Arjavam. अभयम सत्व संशुद्धिर ज्ञान योग व्यवस्थितिः दानं दमश्च यज्ञश्च दानं दमः च दमश्च यज्ञः च यज्ञश्च दानं दमश्च यज्ञश्च स्वाध्यायः तप स्वाध्यायस्तप आर्जवम् अभयम सत्व संशुद्धिर ज्ञान योग व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम्. Substance: fearlessness, purity of thought, steadfastness in knowledge and meditation, charity, self-control, performance of sacrifices, study of scriptures, austerity and simplicity are qualities that signify divine nature. Abhayam sattva samshuddhir jnana yoga vivasthitihi दानम दमश्च यज्ञश्च स्वाध्यायः तप आर्जवम् स्वाध्यायस्तप आर्जवम्. अहिंसा सत्यमक्रोधस् त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम्. अहिंसा सत्यम सत्यम अक्रोधः त्यागः शान्तिरपैशुनम् शान्तिः अपैशुनम्. दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीः ह्रीरचापलम्. अहिंसा सत्यमक्रोधस् त्यागः शान्तिरपैशुनम् दया भूतेष्वलोलुप्त्वम् मार्दवम् ह्रीरचापलम्. भावः: substance, non-violence, truthfulness, absence of anger, renunciation, peace, absence of slander, compassion for all beings, absence of greed, gentleness, modesty, and absence of fickleness are further qualities of divine nature. Ahimsa satyam akrodha tyagah shanti apaishunam daya bhuteshu aloluptvam मार्दवम् ह्रीः अचापलम्. तेजः क्षमा धृतिः शौचमद्रोह नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत. तेजः क्षमा धृतिः शौचम् शौचमद्रोह नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत. तेजः क्षमा धृतिः शौचमद्रोह नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत. Substance: vigor, forgiveness, fortitude, cleanliness, absence of malice, and humility are additional traits of those who are born with divine endowments. Tejah kshama dhrutihi shauchamadroho natimanita bhavanti sampadam daivim abhijatasya bharata. दंभो दर्पो अभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य
पार्थ संपदमासुरीं दंभो दर्पो अभिमानश्च दंभो दर्पो अभिमानश्च क्रोधः पारुष्यमेव च क्रोधः पारुष्यमेव च अज्ञानं च अभिजातस्य अज्ञानं च अभिजातस्य अज्ञानं च अभिजातस्य पार्थ संपदमासुरीं पार्थ संपदमासुरीं Substance: hypocrisy, arrogance, pride, anger, harshness, and ignorance are traits of those possessing a demonic nature. दंभो दर्पो अभिमानश्च क्रोधः पारुष्यमेव च अज्ञानं च अभिजातस्य पार्थ संपदमासुरीम् दैवी संपद विमोक्षाय निबंधाय आसुरी मता माशु च संपदं दैवीं अभिजातोऽसि पांडव दैवी संपद विमोक्षाय निबंधाय आसुरी मता माशु च संपदं दैवीं अभिजातोऽसि पांडव दैवी संपद विमोक्षाय दैवी संपद विमोक्षाय निबंधाय आसुरी मता निबंधाय आसुरी मता माशु च संपदं दैवीं माशु च संपदं दैवीं अभिजातोऽसि पांडव अभिजातोऽसि पांडव Substance: the divine qualities lead to liberation, while the demonic traits result in bondage. Lord Krishna consoles Arjuna, assuring him that he is born with divine endowments and has no reason to worry. दैवी संपत् विमोक्षाय निबंधाय आसुरी मता माशु च संपदं दैवीम् अभिजातः असि पांडव अभिजातोऽसि पांडव द्वौ भूतसर्गौ लोके द्वौ भूतसर्गौ लोके द्वौ भूतसर्गौ लोके अस्मिन् दैव आसुर एव च अस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु आसुरं पार्थ मे शृणु द्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु Substance: there are two types of beings in the world, divine and demonic. The divine nature has been explained earlier, and now Lord Krishna elaborates on the demonic nature. द्वौ भूतसर्गौ लोके द्वौ भूतसर्गौ लोके अस्मिन् दैव आसुर एव च दैवो विस्तरशः प्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च प्रवृत्तिं च निवृत्तिं च जनाः न विदुरात् सुराः जनाः न विदुः आसुराः जनाः न विदुरासुराः जनाः न विदुरासुराः न शौचं नापि चाचारो न शौचं न अपि च आचारो न शौचं नापि चाचारो न सत्यं तेषु विद्यते न सत्यं तेषु विद्यते प्रवृत्तिं च निवृत्तिं च जनाः न विदुः आसुराः न शौचं न अपि च आचारो न सत्यं तेषु विद्यते Substance: demonic beings are ignorant of what is to be done and what is to be avoided. They lack cleanliness, proper conduct and truthfulness. प्रवृत्तिं च निवृत्तिं च जनाः न विदुरासुराः न शौचं नापि चाचारो न सत्यं तेषु विद्यते असत्यम् अप्रतिष्ठन्ते असत्यम् अप्रतिष्ठन्ते जगदाहुरनीश्वरम् जगदाहुरनीश्वरम् अपरस्पर संभूतं किमन्यत् कामहैतुकम् असत्यम् अप्रतिष्ठं ते जगत् आहुः अनीश्वरम् अपरस्पर संभूतं किमन्यत् कामहैतुकम् Substance:
demonic beings believe the world to be unreal, without foundation and without God. They think it exists merely due to lust and chance, denying the moral and divine order. This section from the Bhagavad Gita contrasts divine and demonic qualities, guiding individuals to choose the path of righteousness and liberation. असत्यम अप्रतिष्ठन्ते असत्यम अप्रतिष्ठन्ते जगदाहुरनीश्वरम जगत् आहुः अनीश्वरम अपरस्पर संभूतम किमन्यत् कामहैतुकम किमन्यत् कामहैतुकम। समर्पण डॉक्टर म्यान राघव राजेंद्र प्रसाद, संस्कृत भाषा आचार्य। फोन पे नंबर 9884964182। धन्यवादः। नमस्ते।